नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। देवादिदेव 1008 श्री पार्श्वनाथ भगवान की, आचार्य श्री उमा स्वामी जी महाराज की, संत शिरोमणि आचार्य गुरुवर श्री विद्यासागर जी महामुनि राज की, निर्यापक श्रमण मुनि श्री समता सागर जी महाराज की, निर्यापक श्रमण मुनि श्री देश श्री समय सागर जी महाराज की, निर्यापक श्रमण मुनि श्री योग सागर जी महाराज की, निर्यापक श्रमण मुनि श्री प्रसाद सागर जी महाराज की, निर्यापक श्रमण मुनि श्री वीर सागर जी महाराज की, चंद्र प्रभु सागर महाराज की, पूज्य मुनि श्री निरामय सागर महाराज की, समस्त आचार्य संघ की। अथ आम्नाय स्वाध्याय बेलायं कायोत्सर्ग करोमि। मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। प्रथम अध्यायः। सम्यक् दर्शन ज्ञान चारित्राणि मोक्षमार्गः तत्त्वार्थ श्रद्धानं सम्यक् दर्शनं तन्निसर्गादधिगमाद्वा जीवा जीवा सर्वबंध संवर निर्जरा मोक्षास्तत्त्वं नाम स्थापना द्रव्यभावस्तन्यासः प्रमाणयेरधिगमः निर्देश स्वामित्व साधनाधिकरण स्थिति विधानतः सतसंख्या क्षेत्र स्पर्शन कालांतर भावाल्प बहुत्वैच मतिश्रुतावधि मनः पर्यय केवलानि ज्ञानं तत्प्रमाणे आद्ये परोक्षं प्रत्यक्षमन्यत् मतिः स्मृतिः संज्ञा चिन्ताभिनिबोधित्यनर्थान्तरं तनिन्द्रियानिन्द्रिय निमित्तम् अवग्रहे हावाय धारणः बहु बहु विदक्षिप्राणिस्तानुक्तध्रुवाणां सेतराणाम् अर्थस्य व्यञ्जनस्यावग्रह न चक्षुररिन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वैनिक द्वादश भेदं भवप्रत्ययो वधिर्देवनारकाणां क्षोभं निमित्तः षड्विकल्पः शेषाणां ऋजुविपुलमति मनः पर्यय विशुद्ध प्रतिपाताभ्यां तद्विशेषः विशुद्धिक्षेत्र स्वामी विषयोभ्यो वधि मनः पर्ययोः मतिश्रुतयो निबन्धो द्रव्येषु सर्वपर्यायेषु रूपिष्ववदेः तदनन्तभागे मनः पर्ययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादिनी भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः मतिश्रुतावधयो विपर्ययश्च सदसतोरविशेषादृच्छोपलब्धिरुन्मत्तवत् नैगं संग्रहव्यवहारर्जुसूत्रशब्दसमभिरूढैवं भूतानया इति तत्त्वार्थसूत्रे प्रथमोऽध्यायः। नमो नमः। औपशमिक क्षायिकौ भावो मिश्रश्च जीवस्य स्वतत्त्वमौदैक पारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्त्व चारित्रे ज्ञान दर्शन दान लाभ भोगोपभोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्धयश्चतुस्त्रि त्रिपञ्चभेदाः सम्यक्त्व चारित्र संयमासंयमाश्च गतिकषाय लिंग मिथ्या दर्शना ज्ञाना संयता सिद्धलिश्याश्चतुश्चतुस्त्रैकैकैषड्भेदाः जीव भव्या भव्यत्वानि च उपयोगलक्षणं स द्विविधोष्टचतुर्भेदः संसारिणो मुक्ताश्च स मनस्का मनस्काः संसारेण त्रसस्थावराः पृथिव्यप्त्योजो वायुवनस्पतयः स्थावराः द्वि-इन्द्रियाद्रयस्त्रसाः पंचेन्द्रियाणि द्विविधानि निवृत्त्युपकरणे द्रव्येन्द्रियं लब्ध्युपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षुश्रोत्राणि स्पर्श रस गंध वर्ण शब्दास्तदर्थाः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमण मनुष्यादीनामेकैकविधानि संज्ञिनः समनस्काः विग्रहगतो कर्मयोगः अनुश्रेणीगतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः। एकसमया विग्रहा एकं दोन त्रीन वानहारकः समूर्छन गर्भपादा जन्म सचित्तसित सवृताः सेतरा मिश्राश्चैकशस्तद्युनयः जरायुजाण्डजपोतानां गर्भः देवनारकाणामुपादः शेषाणां समूर्छनम् औदारिक वैक्रिक आहारक तेजस कार्मणानि शरीराणि परम परम सूक्ष्मं प्रदेशतो संख्य गुणं प्राक् तेजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्या चतुर्भ्यः निरुपभोगमन्त्यं गर्भसमूर्छनजमाद्यम् औपपादिकं वैक्रियिकं लब्धिप्रत्ययं च तेजस्मपि शुभं विशुद्धमव्याघाति चारकं प्रमत्तस्य यतस्यैव नारक समूर्छनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिक चर्मोत्तम देहा संख्ये वर्षायुषु न पवर्त्यायुषः इति तत्त्वार्थ सूत्रे द्वितीयोऽध्याय। नमो नमः। रत्नशर्करा बालुका पंक धूमतमो महातमः प्रभाभूमयो घनाम्बु वाताकाश प्रतिष्ठाः सप्ताधोदः तासु त्रिंशत् पंचविंशति पंचदश दश त्रि पंचोनैक नरक शतसहस्राणि पंच चैव यथाक्रमं नारका नित्या शुभतरलेशा परिणाम देह वेदना विक्रियाः परस्परोदीरित दुःखाः संक्लिष्टा सुरोदीरित दुःखाश्च प्राक्चतुर्थ्यः तेष्वेक त्रि सप्त दश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीप लवणोदादय शुभनामानो द्वीप समुद्रः द्विर्द्विर्विष्कम्भः पूर्वपुरपरिक्षेपिणो वलयाकृतयाः तन्मध्ये मेरुनाभिर्वृत्तयोजन शतसहस्रविष्कम्भो जम्बूद्वीपः भरत हेमवत हरिविदेह रम्यक हैरण्यवतेरात्वर्क्षः क्षेत्राणि तद्विभाजिनः पूर्वापरायता हिमवन महाहिमवन निषद नील रुक्मि शिखरिणो वर्षधर पर्वताः हेमार्जुन तपनीय वैरूर्य रजत हेममयः मणि विचित्र पार्श्वा उपरि मूल्ये च तुल्य विस्तारः पद्म महापद्म तिगिंच केसरी महापुंडरिक पुंडरिका हृदास्तेषामुपरि प्रथमो योजन सहस्रायामस्तधर्त विष्कम्भ हृदा दश योजनावगाह तन्मध्ये योजनं पुष्करं तद्विगुण द्विगुणा हृदा पुष्कराणि च तन्निवासिन्यो देव्यः श्रीधृति कीर्ति बुद्धि लक्ष्म्यः पल्लवं स्थितयः स सामानिक परिषत्काः गंगा सिंधु रोहित द्रोहितास्य हरिद्दरी कांता सीता सीतोदा नारी नरकांता सुवर्ण रूप्य कुला रक्ता रक्तोदाः सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त परगाः चतुर्दश नदी सहस्र परिवृत्ता गंगा सिन्ध्वादयो नद्यः भरतः षड्विंशति पंचयोजन शतविस्तारः षट्चैकोनविंशति भागा योजनस्य तद्विगुण द्विगुण विस्तारा वर्षधर वर्षा विदेहान्ताः उत्तरा दक्षिण तुल्याः भरतैरावतयोर्वृद्धिराशो षट्समयाभ्यामुत्सर्पिण्येव सर्पिणभ्यां ताभ्यामपरा भूमयो वस्थिताः एक द्वि त्रि पल्युपं स्थितयो हैमवत खारी वर्षक देव कुर्वकाः ततोत्तराः विदेहेषु संख्यकालाः भरतस्य विष्कम्भो जम्बूद्वीपस्य नवतिशद्भागः द्विर्धातकी खण्डे पुष्करार्धे च प्राङ् मानुष्योत्तरा न मनुष्याः आर्याम्लेशाश्च भरतैरावत विदेहा कर्मभूमयो न्यत्र देवकृत्तरकुरुभ्यः नृस्तति परावरे त्रिपल्लुक महान्तर्मुहूर्ते तिर्यज्ञो निजानां च इति तत्त्वार्थसूत्रे तृतीय अध्यायः। नमो नमः। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेशाः दशाष्टपञ्चद्वादश विकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामानिक त्रयस्त्रिंश पारिषदात्मरक्ष लोकपालानिक प्रकीर्णकाभियोग किल्बिषिकाश्चैकशः त्रयस्त्रिंश लोकपालवर्जा व्यन्तर्ज्योतिष्काः पूर्वयो द्वीन्द्राः काय प्रविचारा आ ऐशानात् शेषा स्पर्श रूप शब्द मनः प्रविचाराः परे प्रविचाराः भवनवासिनो सुरनाग विद्युत सुपर्णाग्नि वातस्तनितो दधि द्वीप दिक्कुमाराः व्यंतरा किन्नर किम पुरुष महोरोग गंधर्व यक्ष राक्षस भूत पिशाचाः ज्योतिष्काः सूर्याचंद्रमसो ग्रह नक्षत्र प्रकीर्णक तारकाश्च मेरु प्रदक्षिणा नित्यगतय नृलोके तत्कृतः कालविभागः बहिरविस्थिताः वैमानिकाः। कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि सौधर्मेशान सानत्कुमार माहेन्द्र ब्रह्मोत्तर लान्तो कापिष्ट शुक्र महाशुक्र शतासहस्रारेशवानद प्राणतयो रानना चतुयोर्नवसु ग्रैवेकेषु विजय वैजयंत जयंता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुख दितिलेशा विशुद्धीन्द्रियावधि विषयतोधिकाः गति शरीर परिग्रहाभिमानतो हीनाः पीत पद्म शुक्ललेशा द्वि त्रि शेषेषु प्राग्रेवेकेभ्यः कल्पाः ब्रह्मलोकालया लोकान्तिकाः सारस्वतादित्यवैनिरूनगर्ततोय तुषिताव्याबाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिकमनुष्येभ्यः शेषास्तिर्यज्ञोनयः स्थितिरसुरनागसुपर्णद्वीपशेषाणां सागरोपम त्रिपल्योपमार्धहीनमितः सौधर्मैशान्यो सागरोपमे अधिके सानत्कुमार माहेन्द्रयो सप्त त्रि सप्त नवेकादश त्रयोदश पंचदशभिरधिकानि तु आर्नाच्युता दुर्धौ मेकैकेन्नवसु ग्रैवेकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्युपमधिकं परतः परतः पूर्वा पूर्वानन्तरा नारकाणां च द्वितीयादिषु दशवर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणां च परापल्युपमधिकं ज्योतिष्काणां च तदष्टभागोपरा लोकान्तिकानामष्टौ सागरोपमानि सर्वेषाम् इति तत्त्वार्थसूत्रे चतुर्थाध्यायः। नमो नमः। अजीव काया धर्मा धर्माकाश पुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्य रूपाणि रूपिणः पुद्गलाः आकाशादेक द्रव्याणि निष्क्रियाणि च असंख्येयाः प्रदेशा धर्मा धर्मेक जीवानाम् आकाशस्यानन्तः संख्यया संख्ययाश्च पुद्गलानां नाणोः लोकाकाशिवगाः धर्माधर्मयोः कृत्स्ने एक प्रदेशादिषु भाज्यः पुद्गलानाम् असंख्य भागादिषु जीवानां प्रदेश संहार विसर्पाभ्यां प्रदीपवत् गतिस्थित्युपग्रहो धर्माधर्मयो रूपकाराः आकाशस्यावगाः शरीरवाङ्गमनाः प्राणापानाः पुद्गलानां सुख दुख जीवित मरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तना परिणाम क्रियाः परत्वा परत्वे च कालस्य स्पर्शरस गन्धवर्णवन्तः पुद्गलाः शब्दबन्ध सूक्ष्म स्थौल्य संस्थान भेदतमच्छाया तपोद्युतवन्तश्च अणवाहि स्कन्धाश्च भेदसंगातेभ्यः उत्पद्यन्ते भेदादणुः भेदसंगाताभ्यां चाक्षुषः सद्रव्यलक्षणम् उत्पाद व्ययद्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पितसिद्धे स्निग्धरुक्षद्वाद्बन्धः न जघन्यगुणानां गुणसाम्ये सदृशानां द्वैधिकादिगुणानां तु बन्धेदिकौ पारिणामिकौ च गुणपर्ययवद्द्रव्यं कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणाः गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे पंचमोऽध्याय। नमो नमः। काय वांगमनः कर्मयोगः स आस्रवः शुभः पुण्यस्याशुभः पापस्य स कषाया कषायोः सांप्रायिकेर्यापथयोः इन्द्रकषायाव्रतक्रियाः पंचचतुःपञ्चविंशति संख्याः पूर्वस्य भेदाः तीव्रमन्द ज्ञाताज्ञातभावाधिकरण वीर्य विशेषेभ्यस्तद्विशेषः अधिकरणं जीवा जीवाः आद्यं संरंभ समारंभारंभयो कृतकारितानुमतकषाय विशेषैस्त्रिस्त्रिश्चतुश्चैकशः निर्वर्तना निक्षेप संयोग निसर्गाद्वि चतुर्द्वि त्रिभेदाः परं तत्प्रदोष निर्णव मात्सर्यान्तराय साधनोपघाता ज्ञान दर्शनावर्णयोः दुःख शोक तापाक्रन्दन वत्परिदेव नान्यात्म परोभय स्थानान्य सद्वेदस्य भूतवृत्त्यनुकम्पादान सराग संयमादि योगाः क्षान्ति शौच मिति सद्वेद्यस्य केवलीश्रुतसंग धर्म देवावर्णवादो दर्शन मोहस्य कषायो दयातीव्र परिणामश्चारित्र मोहस्य बहुवारंभ परिग्रहत्वं नारकस्यायुषः माया तिर्यग्योनयस्य अल्पारंभ परिग्रहत्वं मानुषस्य स्वभावमार्दवं च निःशीलव्रतत्वं च सर्वेषां। सराग संयम संयमा संयमा काम निर्जला बाल तपांसी दैवस्य सम्यक्त्वं च युगवक्रता विसंवादनं च शुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शीलव्रतस्नति चारुभीक्ष्ण ज्ञानोपयोग सम्यगौ शक्तिस्तत्याग तपसी साधु समाधिर्वैयारुत्य करणमर्धराचार्य बहुश्रुत प्रवचन भक्ति अतावश्यका परिहानिर्मार्ग प्रभावना प्रवचन वत्सलत्वमिति तीर्थकरत्वस्य परात्मनिंदा प्रशंसे सदसद्गुणोच्छोदनानोद भावने च निचैर्गोत्रस्य तद्विपर्यो निचैरुत्तिनत्सैको चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थसूत्रे षष्ठोऽध्यायः। नमो नमः। हिंसानृत्सेय ब्रह्म परिग्रहेभ्यो विरतिव्रतं देश सर्वतनु महति तत्स्थैर्यार्थं भावनाः पंच पंच वाङ्मनोगुप्तिर्या दान निक्षेपण समित्या लोकितपान भोजनानि पंच क्रोध लोभ भीरुत्व हास्य प्रत्याख्यानान्यनुविभाषणं च पंच शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादाः पंच स्त्रीराग कथा श्रवण तन्मनोहरांग निरीक्षण पूर्वरतानुस्मरण विशिष्टरस स्वशरीर संस्कार त्यागाः पंच मनोज्ञा मनोगिन्द्रिय विषय राग द्वेष वर्जनानि पंच हिंसादिष्विहा पुत्रा मुत्रापायावद् दर्शनं दुःखमेव वा मैत्री प्रमोद कारुण्य माध्यस्थानि च सत्त्वगुणाधिक्लिश्यमाना विनयेषु जगत्काय स्वभावो वा संवेग वैराग्यार्थं प्रमत्तयोगात् प्राण व्यपरोपणं हिंसा असद्भिदान मनृतम् अदत्तादानं स्तेयं मैथुनम ब्रह्म मूर्छा परिग्रह निःशल्यवृत्ति अगारे नगारश्च अनुव्रतोगारी दिग्देशानर्थदंड विरति सामायिक प्रोषधुपास भोग परिभोग परिमाणा तिथि संविभाग व्रत संपन्नश्च मारणान्तिकीं सल्लेखनां जोषिता शंकाकांक्षा विचिकित्सान्य दृष्टि प्रशंसा संस्तवाः सम्यक् दृष्टिरतिचाराः व्रतशैलेषु पंच पंच यथाक्रमं बन्धवदच्छेदाति भारारोपणान्न पान निरोधः मिथ्योपदेशरो व्याख्यान कुटलेख क्रियान्यासापहार साकार मंत्र भेदः स्तेन प्रयोग तदा रतादान विरुद्ध राज्यातिक्रम हीनाधिक मानोन्मान प्रतिरूपक व्यवहारः परविवाह कर्णेत्वरिका परिग्रहिता परिग्रहिता गमनानंग क्रीडा काम तीव्राभिनिवेशः क्षेत्र वास्तु हिरण्य सुवर्ण धन धान्य दासी दास कुप्य भाण्ड प्रमाणातिक्रमः ऊर्ध्वाधस्तिर्यग् व्यतिक्रम क्षेत्र वृद्धि स्मृत्यन्तराधानानि आनयन प्रेक्ष्य प्रयोग शब्द रूपानुपात पुद्गलक्षेपाः कंदर्प कौत्कुच मौखर्या समीक्षाधिकरणोपभोग परिभोग नर्तक्यानि योग दुष्प्रणिधानादर स्मृत्यनुपस्थानानि अप्रत्यवेक्षिता प्रमाजितोत्सर्गादान संस्तरोपक्रमणानादर स्मृत्यनुपस्थानानि सचित्त संबंध समिश्राभिशोदुः पक्वहाराः सचित्त निक्षेपापिधान परव्यपदेश मात्सर्या कालातिक्रमाः जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहातं स्वस्याति सर्गौ दानं विधि द्रव्य दातृपात्र विशेषात् तद्विशेषः इति तत्त्वार्थसूत्रे सप्तमोऽध्याय। नमो नमः। मिथ्या दर्शना विरति प्रमाद कषाय योगा बंध हेतवः स कषायत्वात् जीवः कर्मणो योग्यान पुद्गला नादत्ते स बंधः प्रकृतिस्थित्यनुभव प्रदेशात् तद्विदयः आद्यो ज्ञान दर्शन वरन वेदनीय मोहिनी यायुर्नाम गोत्रांतरायाः पंच नव द्वेष्टा विंशति चतुर्द्वि चत्वारिंशत् द्वि पंच भेदा यथाक्रमं मतिसृतावधि मनः पर्यय केवलानां चक्षुरचक्षुरवधि केवलानां निद्रा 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 प्रचला प्रचला प्रचलस्त्यानग्रद्धश्च सद सद वेद्ये दर्शन चारित्र मोहनीया कषाय कषाय वेदनीयाख्यास त्रि द्वि नव षोडश भेदाः सम्यक्त्व मिथ्यात्व तदुभयान्न कषाय कषायो हास्य रत्यरति शोक भय जुगुप्सा स्त्री पुन्नपुंसक वेदा अनंतानुबंधे प्रत्याख्यान प्रत्याख्यान सुंजलन विकल्पाच्चैकशः क्रोध मान माया लोभः नारक तिर्यग्योन मानुष दैवानि गति जाति शरीरा अंगोपान निर्माण बंधन संघात संस्थान सहनन स्पर्श रस गंध वर्णानुपूर्व्य गुरु लघुपघात परघाता तपोज्जोत्सवास विहायोगतयः प्रत्येक शरीर त्रस सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्थिरा देह यशः कीर्ति सेतरानि। तीर्थकरत्वं च उच्चैर्नीचैश्च दानलाभभोगोपभोगवीर्याणाम् आदितस्तिसृणामन्तरायस्य च 30 सागरोपम कोटिकोट्याः परास्थितिः 70 मोहनीयस्य 20 नामगोत्रयोः 33 सागरोपमान्यायुषः अपरा 12 मुहूर्ता वेदनीयस्य नामगोत्रयोरष्टौ शेषाणां मयस्करमुहूर्ता विपाकोऽनुभवः स यथानाम ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योगविशेषात् सूक्ष्मे क्षेत्रावगाहास्थिताः सर्वात्मप्रदेशेष्वनन्तानन्तप्रदेशाः सद्वेद्य शुभायुर्नामगोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वासूत्रे अष्टमोऽध्यायः। नमो नमः। आस्रवः निरोधः संवरः स गुप्ति समिति धर्मानुप्रेक्षा परिचयजै चारित्रैः तपसा निर्जराच्च सम्यग्योग निग्रहो गुप्तिः ईर्ष्याभासेषणादान निक्षेपोत्सर्गाः समितयः उत्तमक्षमामार्दवार्जवशौच सत्य संयम तपस्त्यागिञ्चन्य ब्रह्मचर्याणि धर्माः अनित्या शरण संसारैकत्वान्यत्वा शुचास्रव संवर निर्जरा लोक बोधि दुर्लभ धर्मा स्वाख्यातत्वानुचिन्तन मनुप्रेक्षाः मार्गाच्यवन निर्जरार्थं परिषोढव्याः परिशः क्षुत्पिपासा शीतोष्णदंशमशक नाज्ञारति स्त्रीचर्या निषद्या शय्याक्रोश वद याचना लाप रोग तृणस्पर्श मल सत्कार पुरस्काराः प्रज्ञा ज्ञान दर्शनानि सूक्ष्म साम्प्राच्छदमस्तवीत रागयोश्चतुर्दश एकादश जिनेः बादर संप्राये सर्वे ज्ञानावरणे प्रज्ञा ज्ञाने दर्शन मोहांतरायोर्दर्शनालाभौ चारित्र मोहे नाज्ञा स्त्री रति स्त्री निषद्या क्रोच याचना सत्कार पुरस्काराः वेदिनीये शेषाः एकादयो भाज्या युगपदे कस्मिन्नेकोनविंशति सामायिकच्छेदुपस्थापना परिहार विशुद्धि सूक्ष्म साम्प्रा यथाख्यातमिति चारित्रम् अंशनाओ मौदर्य रुक्ति परिसंख्यान रस परिताग विविक्त शय्यासन काय क्लेशा बाह्यं तपः प्रायश्चित विनय वैयारुत्य स्वाध्याय विसर्ग ध्यानान्युत्तरं नवचतुर्दश पंच द्विभेदा यथाक्रमं प्राग्ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक विसर्ग तपश्छेद परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचारोपाध्याय तपस्वी शैक्षण ग्रहण गणकुल संग साधु मनोज्ञानां वाचना प्रच्छानोपरीक्षा आम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपध्ययो उत्तम शयनन सैकाग्र चिंता निरोधो ध्यान महांतर मुहूर्तात् आर्त रौद्र धर्म्य शुक्लानि परे मोक्ष हेतु आर्त मनोज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृति समन्वाहाराः विपरीतन मनोज्ञस्य वेदनायाश्च निदानां च तद्विरत देशविरत प्रमत्त संयतानां हिंसानस्तेय विषय संरक्षणेभ्यो रौद्रमविरत देशविरतयो आज्ञापा विपाक संस्थान विचयाय धर्म्यं शुक्ले चाद्य पूर्वविदः परे केवलिनः पृथक्त्वैकत्व वितर्क सूक्ष्म क्रिया प्रतिपाति विपरत क्रिया निवृत्तिनि त्रैग योग काय योगा योगानाम एकाश्रवे सविर्तक विचारे पूर्वे अविचारं द्वितीयं वितर्कः श्रुतं विचारोर्थ व्यंजन योग संक्रांतिः सम्यक दृष्टि श्रावक विरतानंत वियोजक दर्शन मोह क्षपकोप शमकोप शांत मोह क्षपक क्षीण मोह जिनाः क्रमशो संख्य गुण निर्जराः पुलाक बकुश कुशील निर्ग्रंथ स्नातकः निर्ग्रंथः संयम श्रुत प्रतिसेवना तीर्थ लिंग लेश्योपपाद स्थान विकल्पतः साध्यः इति तत्त्वार्थ सूत्रे नवमोऽध्याय। नमो नमः। मोक्षयाज ज्ञान दर्शनावरणांतराय क्षयाश्च केवलं बंध हेतुभाव निर्जराभ्यां कृष्ण कर्म विप्रमोक्षो मोक्षः औपशमिकादि भव्यत्वानां च अन्यत्र केवल सम्यक्त्व ज्ञान दर्शन सिद्धत्वेभ्यः तदनंतर मूर्ध्वं गच्छत्या लोकान्तात् पूर्वप्रयोगादसंक्त्वाद् बंधश्च छेदात् तथा गति परिणामाश्च आविद्ध कुलाल चक्रवत व्यपगत लेपालाबु वदरण्ड बीज वदग्निशिखावच्च धर्मास्ति काया भावात् क्षेत्र काल गति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधि ज्ञानावगाहनांतर संख्याल्प बहुत्वतः साध्यः इति तत्त्वार्थ सूत्रे दशमोऽध्यायः। नमो नमः। अक्षरमात्रपदस्वरहीनं व्यञ्जनसन्धिविवर्जितरेफं साधुभिरत्र मम क्षमितव्यं को न विमुह्यति शास्त्रसमुद्रे। दशाध्याये परिच्छिन्ने तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवैः। तत्त्वार्थसूत्रकर्तारं गृद्धपिच्छोपलक्षितं वन्दे गणित्रसञ्जात मुमास्वामी मुनीश्वरम्। आचार्य श्री उमा स्वामी जी महाराज की जय। संत शिरोमणि आचार्य गुरुवर श्री विद्यासागर जी महाराज की जय।